देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकणाय नमः बलविकणाय नमः बलाय नमः बलप्रवदनाय नमः सर्वभूतदमनाय मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते आसुतेभ्यां तत्पुरुषाय विद्महे तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपते ब्राह्मणोऽधिपते ब्रह्मा शिवो मे अस्तु सदा शिवो मा शिवो नामास्तुतिमनिर्दिष्टे अस्तु मामाहिको से हे निवर्तयाम्यायुगेनाध्याय प्रजननाय राय श्लोकाय सुप्रजा सुवेज्याय विश्वानि देव सविततुरतानि परा सुवाजतवदतन्न आसुवाद्यौः शान्तिरन्तरिक्षको पृथवे शान्तिरापः शान्तिरोगदयः शान्तिः परस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिः सामा शान्तिरेति काम्बा एकवेदाना